श्रीशनिरक्षास्तोत्रम्। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः। श्रीशनैश्चर देवता। श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः। श्रीशनैश्चर देवता। श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः। श्रीशनैश्चर देवता। श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु। शिखिकण्ठनिबहश्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातुखिलं वपुः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः। श्रीशनैश्चर देवता। श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु शिखिकण्ठनिबहश्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातुखिलं वपुः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः। श्रीशनैश्चर देवता। श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु शिखिकण्ठनिबहश्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातुखिलं वपुः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः। श्रीशनैश्चर देवता। श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातुखिलं वपुः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्री शनिस्तवराजस्य सिन्धुद्वीप ऋषिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातुखिलं वपुः। श्रीनारद उवाच। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकार स्तवमुत्तमं। विनियोगः। अस्य श्री शनिस्तवराजस्य सिन्धुद्वीप ऋषिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हद्रि शनैश्चर देवताय नमः। सर्वांगे शनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटिराक्षोद्रसो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धो संवर्तकः पातु भुजो मे भैदोऽवतु। सोरी मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वत्रो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातुखिलं वपुः। फलश्रुतिः। रक्षामेतां पठे नित्यं सौरे नाम्राबले युतं। सुखी पुत्री चिरायुष्य सौभवे नात्र संशयः। इति श्री शनिरक्षास्तवः सम्पूर्णम्।